दशकं 44 नामकरणं सान्द्रारागं गूढं वसुदेवगिरा कर्तुं ते गूढं वसुदेवगिरा कर्तुं ते निष्क्रियस्य संस्कारान् हृद्गतहोरातत्वो गर्गमुनिः गर्गमुनिः त्वद्गृहं विभोगतवान् गूढं वसुदेवगिरा कर्तुं ते निष्क्रियस्य संस्कारान् हृद्गतहोरातत्वो गर्गमुनिः त्वद्गृहं विभोगतवान् नन्दोतनन्दितात्मा बृन्दिष्टं मानयन्नमुं यमिनां नन्दोतनन्दितात्मा बृन्दिष्टं मानयन्नमुं यमिनां मन्दस्मितार्द्रमूचे त्वत्संस्कारान् विधातुम् उत्सुकदीः मन्दस्मितार्द्रमूचे त्वत्संस्कारान् विधातुमुत्सुकदीः नन्दोतनन्दितात्मा बृन्दिष्टं मानयन्नमुं यमिनां मन्दस्मितार्द्रमूचे त्वत्संस्कारान् विधातुमुत्सुकदीः यदुवंशाचार्यत्वात् सुनिवृत्तम् इदमार्यकार्यमिति कथयन् यदुवंशाचार्यत्वात् सुनिवृत्तम् इदमार्यकार्यमिति कथयन् गर्गो निर्गतपुलकः चक्रे तव शाग्रजस्य नामानि गर्गो निर्गतपुलकः चक्रे तव शाग्रजस्य नामानि यदुवंशाचार्यत्वात् सुनिवृत्तम् इदमार्यकार्यमिति कथयन् गर्गो निर्गतपुलकः चक्रे तव शाग्रजस्य नामानि कथमस्य नाम कुर्वे सहस्रनाम्नो हि अनन्तनाम्नो वा कथमस्य नाम कुर्वे सहस्रनाम्नो हि अनन्तनाम्नो वा इति नूनं गर्गमुनिः चक्रे तव नामरहसि विभो इति नूनं गर्गमुनिः चक्रे तव नामरहसि विभो कथम् अस्य नाम कुर्वे सहस्रनाम्नो हि अनन्तनाम्नो वा इति नूनं गर्गमुनिः चक्रे तव नामरहसि विभो कृषिधातुणकाराभ्यां सत्तानन्दात्मतां किलाभिलभत् कृषिधातुणकाराभ्यां सत्तानन्दात्मतां किलाभिलभत् जगदगकर्षित्वं वा कथयदृशिः कृष्णनाम ते व्यतनोत् जगदगकर्षित्वं वा कथयदृशिः कृष्णनाम ते व्यतनोत् कृषिधातुणकाराभ्यां सत्तानन्दात्मतां किलाभिलपत् जगदगकर्षित्वं वा कथयदृशिः कृष्णनाम ते व्यतनोत् अन्यांश्च नामभेदान् व्याकुर्वन् अग्रजे च रामादीन् अन्यांश्च नामभेदान् व्याकुर्वन् अग्रजे च रामादीन् अधिमानुषानुभावं न्यगदत्वामप्रकाशयन् पित्रे अधिमानुषानुभावं न्यगदत्वाम् अप्रकाशयन् पित्रे अन्यांश्च नामभेदान् व्याकुर्वन् अग्रजे च रामादीन् अतिमानुषानुभावं न्यगदत्वामप्रकाशयन् पित्रे
स्निह्यति यस्तव पुत्रे मुह्यति स न मायिकैः पुनः शोकैः स्निह्यति यस्तव पुत्रे मुह्यति स न मायिकैः पुनः शोकैः दृह्यति यः स तु नश्येति इत्यवदत् ते महत्त्वं ऋषिवर्यः दृह्यति यः स तु नश्येति इत्यदुवदत् ते महत्त्वं ऋषिवर्यः स्निह्यति यस्तव पुत्रे मुह्यति स न मायिकैः पुनः शोकैः दृह्यति यः स तु नश्येदित्यवदत् ते महत्त्वं ऋषिवर्यः जेष्यति बहुतरदैत्यान् नेष्यति निजबन्धुलोकममलपदं जेष्यति बहुतरदैत्यान् नेष्यति निजबन्धुलोकममलपदं श्रोष्यति सुविमलकीर्तिः अस्येति भवद्विभूतिं ऋषिरुचे श्रोष्यति सुविमलकीर्तिरस्येति भवद्विभूतिं ऋषिरुचे जेष्यति बहुतरदैत्यान् नेष्यति निजबन्धुलोकममलपदं श्रोष्यति सुविमलकीर्तिरस्येति भवद्विभूतिं ऋषिरुचे अमुनैव सर्वदुर्गं तरितास्तकृतास्तमत्र तिष्ठध्वम् अमुनैव सर्वदुर्गं तरितास्तकृतास्तमत्र तिष्ठध्वं हरिरेवेद्य न विलपन् इत्यादि त्वाम् अवर्णयत् स मुनिः हरिरेवेद्य न विलपन् इत्यादि त्वाम् अवर्णयत् स मुनिः अमुनैव सर्वदुर्गं तरितास्तकृतास्तमत्र तिष्ठध्वं हरिरेवेद्य न विलपन् इत्यादि त्वाम् अवर्णयत् स मुनिः गर्गेत निर्गतेऽस्मिन् नन्दितनन्दादि नन्द्यमानस्त्वं गर्गेत निर्गतेऽस्मिन् नन्दितनन्दादि नन्द्यमानस्त्वं मद्गतमुद्गतकरुणो निर्गमय श्रीमरुत्पुराधीश मद्गतमुद्गतकरुणो निर्गमय श्रीमरुत्पुराधीश गर्गेत निर्गतेऽस्मिन् नन्दितनन्दाधिनन्द्यमानस्त्वं मद्गतमुद्गतकरुणो निर्गमय श्रीमरुत्पुराधीश श्रीहरये नमः।